આપ સૌને મારા જય શ્રી કૃષ્ણ યુટ્યુબ ચેનલ વ્રત કથાઓમાં આપનું સ્વાગત છે આજે આપણે આ વિડીયો ના એકસો આઠ નામનો જાપ કરીશું મહાકાલેશ્વરમ રૂદ્રમ જ્યોતિર્લિંગ નમામ્યા મૃત્યુયમ મહાદેવમ शङ्करं सुखदायकम् ॐ शिवाय नमः ॐ महेश्वराय नमः ॐ शम्भवे नमः ॐ पिनाकिने नमः ॐ शशिशेखराय नमः ॐ वामदेवाय नमः ॐ विरूपाक्षाय नमः ॐ कर्पदीने नमः ॐ नीललोहिताय नमः ॐ शंकराय नमः ॐ शूलपाणिने नमः ॐ ख नमः ॐ विष्णुवल्लभाय नमः ॐ शिपिविष्टाय नमः ॐ अम्बिकानाथाय नमः ॐ कण्यठाय नमः ॐ भक्तवत्सलाय नमः ॐ भवाय नमः ॐ शर्वाय नमः ॐ त्रिलोकेशाय नमः ॐ शितिकर्णाय नमः ओम शिवा प्रियाय नम उग्रा नम ओ नम कम नम ओं अंधकारशूर शुदा नम ओ गंगाधराय नम ओं ललाटाक्षाय नम ओ कलिकालाय नम कृपानिधये नमः ॐ भीमाय नमः ॐ परशुहस्ताय नमः ॐ मृगपाणये नमः ॐ जटाधराय नमः ॐ कैलाशवासिने नमः ॐ कवचिने नमः ॐ कठोराय नमः ॐ त्रिपुरान्तकाय नमः ॐ वृषागाय नमः ॐ वृषभारुठाय नमः ॐ भस्मोद्रिलिप्तविग्रहाय नमः ॐ श्यामप्रियाय नमः ॐ स्वरमयाय नमः ॐ त्रयीमृते नमः ॐ अनिश्वराय नमः ॐ सर्वज्ञाय नमः ॐ परमात्मने नमः ॐ सोमसूर्याग्निलोचनाय नमः ॐ हविषे नमः ॐ यज्ञमयाय नमः ॐ सोमाय नमः ॐ पञ्चवक्त्राय नमः ॐ सदाशिवाय नमः ॐ विश्वेश्वराय नमः ॐ वीरभद्राय नमः ॐ गणनाथाय नमः ॐ प्रजापते नमः ॐ हिरण्यरेतसे नमः ॐ दुर्गशाय नमः ॐ गिरिशाय नमः ॐ अन्धाय नमः ॐ भृगुभृषणाय नमः ॐ भृगाय नमः ॐ गिरिधन्वे नमः ॐ गिरिप्रियाय नमः ॐ कृतिवासे नमः ॐ पुराराते नमः ॐ भगवते नमः ॐ प्रमथाधिपाय नमः ॐ मृत्युञ्जयाय नमः क्ष्मतन्वे नमः ॐ जगद्व्यापिने नमः ॐ जगद्गुरुवे नमः ॐ व्योमकेशाय नमः महाशेन जनकाय नमः ॐ चारुविक्रमाय नमः रुद्राय नमः ॐ भूतपते नमः ॐ स्थाणवे नमः ॐ अहिबुद्ध्याय नमः ॐ दिगम्बराय नमः ॐ अष्टमूर्तये नमः ॐ अनेकात्मने नमः ॐ सात्विकाय नमः ॐ शुद्धविग्रहाय नमः ॐ शाश्वताय नमः ॐ खण्ड्यपर्शवे नमः ॐ रजसे नमः ॐ पाशविमोचनाय नमः ॐ मृडाय नमः ॐ पशुपते नमः ॐ देवाय नमः ॐ महादेवाय नमः ॐ अव्याय नमः ॐ हरे नमः ॐ भगनेत्रभिदे नमः अव्यक्ताय नमः, ओम दक्षाद्वहराय नमः, ओम हराय नमः, ओम नम नमः, ओम अव्यग्राय ओम ओं नमः ओम सहस्त्रपद नमः ओम अपवर्गप्रदाय नमः, ओम अनंताय नमः ओम तारकाय नमः, ओम परमेश्वराय नमः, ओम त्रिलोचनाय नमः, इति श्री नम शतनामावली शाप्त ओम नमः शिवाय। नम व्रत कथाओं तरफ आप सोने पवित्र श्रावण मास मासुभकामनाओ પવિત્ર શ્રાવણ માસમાં ભગવાન શિવની આરાધના માટેના વિવિધ વિડીયો તેમજ શ્રાવણ માસમાં આવનાર બધા જ વ્રતોની વિધિ વાર્તા આરતી થાળ વગેરે અમારી ચેનલ વ્રત કથાઓ પર ગુજરાતી ભાષામાં ઉપલબ્ધ રહેશે આવા ભક્તિભર્યા વિડીયો માટે અમારી ચેનલ વ્રત કથાઓને સબસ્ક્રાઈબ કરો અને બે લાયકનને પ્રેસ કરો જેથી અમારા વિડીયોની જાણકારી તમને મળતી રહે હર હર મહાદેવ હર